अथ लिंग निष्ठास्थलम् अस्य माहेश्वरस्योक्तम् अस्य माहेश्वरस्योक्तम् लिंगनिष्ठामहास्थलम् लिंगनिष्ठामहास्थलम् प्राणात्ययेपि संपन्ने प्राणात्ययेपि संपन्ने यदत्याज्यं विधीयते यदत्याज्यं विधीयते अपगच्छतु सर्वस्वं अपगच्छतु सर्वस्वं शिरश्छेदनमस्तु वा शिरश्छेदनमस्तु वा माहेश्वरो न मुञ्चेत माहेश्वरो न मुञ्चेत लिङ्गपूजामहाव्रतम् लिङ्गपूजामहाव्रतम् लिङ्गपूजाम कृत्वा तु लिङ्गपूजाम कृत्वा तु येन भुञ्जन्ति मानवाः येन भुञ्जन्ति मानवाः तेषां महात्मनां हस्ते तेषां महात्मनां हस्ते मोक्षलक्ष्मीरुपस्थिता मोक्षलक्ष्मीरुपस्थिता किमन्यैर्धर्मकलिलैः किमन्यैर्धर्मकलिलैः कीकशार्थप्रदायिभिः कीकशार्थप्रदायिभिः साक्षान्मोक्षप्रदः शम्भो साक्षान्मोक्षप्रदः शम्भो धर्मो लिङ्गार्चनात्मकः धर्मो लिङ्गार्चनात्मकः अर्पितेनान्नपानेन अर्पितेनान्नपानेन लिङ्गे नियमपूजिते लिङ्गे नियमपूजिते ये देहवृत्तिं कुर्वन्ति ये देहवृत्तिं कुर्वन्ति महामाहेश्वराहिते महामाहेश्वराहिते चिन्मये शांकरे लिंगे चिन्मये शांकरे लिंगे स्थिरं येषां मनः सदा स्थिरं येषां मनः सदा विमुक्तेतर सर्वार्थम् विमुक्तेतर सर्वार्थम् ते शिवानात्र संशयः ते शिवानात्र संशयः लिङ्गे यस्य मनोलीनम् लिङ्गे यस्य मनोलीनम् लिङ्गस्तुतिपरा च वाक् लिङ्गस्तुतिपरा च वाक् लिङ्गार्चनपरौ हस्तौ लिङ्गार्चनपरौ हस्तौ सरुद्रो नात्र संशयः सरुद्रो नात्र संशयः लिङ्गनिष्ठस्य किं तस्य लिङ्गनिष्ठस्य किं सस्य कर्मणा स्वर्गहेतुना कर्मणा स्वर्गहेतुना नित्यानन्द शिव प्राप्तिः नित्यानन्द शिव
प्राप्तिः यस्य शास्त्रेषु निश्चिता यस्य शास्त्रेषु निश्चिता लिङ्गनिष्ठा परं शान्तम् लिङ्गनिष्ठा परं शान्तम् भूतिरुद्राक्षसंयुतम् भूतिरुद्राक्षसंयुतम् प्रशंसन्ति सदा कालम् प्रशंसन्ति सदा कालम् ब्रह्माद्या देवता मुदा ब्रह्माद्या देवता मुदा इति लिङ्गनिष्ठास्थलम् अथ पूर्वाश्रयनिरसनस्थलम् लिङ्गैकनिष्ठहृदयः लिङ्गैकनिष्ठहृदयः सदा माहेश्वरो जनः सदा माहेश्वरो जनः पूर्वाश्रयगतान् धर्मान् पूर्वाश्रयगतान् धर्मान् त्यजेत् स्वाचाररोधकान् त्यजेत् स्वाचाररोधकान् स्वजातिकुलजान् धर्मान् स्वजातिकुलजान् धर्मान् लिङ्गनिष्ठा विरोधिनः लिङ्गनिष्ठा विरोधिनः त्यजन् माहेश्वरो ज्ञेयः त्यजन् माहेश्वरो ज्ञेयः पूर्वाश्रयनिरासकः पूर्वाश्रयनिरासकः शिवसंस्कारयोगेन शिवसंस्कारयोगेन विशुद्धानां महात्मनां विशुद्धानां महात्मनां किं पूर्वकालिकैर्धर्मैः किं पूर्वकालिकैर्धर्मैः प्राकृतानां हि ते मताः प्राकृतानां हि ते मताः शिवसंस्कारयोगेन शिवसंस्कारयोगेन शिवधर्मानुषङ्गिणां शिवधर्मानुषङ्गिणां प्राकृतानां न धर्मेषु प्राकृतानां न धर्मेषु प्रवृत्तिरुपपद्यते प्रवृत्तिरुपपद्यते विशुद्धाः प्राकृताश्चेति विशुद्धाः प्राकृताश्चेति द्विविधा मानुषा स्मृताः द्विविधा मानुषा स्मृताः शिवसंस्कारिणः शुद्धाः शिवसंस्कारिणः शुद्धाः प्राकृता इतरे मताः प्राकृता इतरे मताः वर्णाश्रमादिधर्माणां वर्णाश्रमादिधर्माणां व्यवस्था हि द्विधा मता व्यवस्था हि द्विधा मता एका शिवेन निर्दिष्टा एका शिवेन निर्दिष्टा ब्रह्मणा कथिता परा ब्रह्मणा कथिता परा शिवोक्तधर्मनिष्ठा तु शिवोक्तधर्मनिष्ठा तु
शिवाश्रमनिषेविणाम् धर्मः पैतामहः स्मृतः शिवसंस्कारयुक्तेषु जातिभेदो न विद्यते काष्ठेषु वह्निदग्धेषु यथारूपं न विद्यते तस्मात् सर्वप्रयत्नेन शिवसंस्कारसंयुतः जातिभेदं न कुर्वीत शिवभक्ते कदाचन इति पूर्वाश्रयनिरसनस्थलम्।